नमस्ते प्रिय प्रेक्षक अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 50तमः श्लोकः अहमत्र पठामि। बुद्धियुक्तो जहादीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। अनन्तरं श्लोकस्य पदच्छेदः। बुद्धियुक्तः जहादि इह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। अतः श्लोकस्य अन्वयः बुद्धियुक्तः इह सुकृतदुष्कृते उभे जहादि तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। अनन्तरं श्लोकस्य सारांशः भवन्तः शृण्वन्तु। सुखदुःखेषु समत्वबुद्धिं प्राप्तः योगी ऐहिकलोके एव सुकृतदुष्कृतानि त्यजति। हे अर्जुन, अतः एव त्वं ज्ञानोपायमयाय निष्कामकर्मयोगाय यज्ञं कुरु। यतः कर्मसु कुशलता एव योगः इत्युच्यते। धन्यवादः।